श्रीकृष्ण स्तोत्रम्। नारायण उवाच। वरं वरेण्यं वरदं वरार्हं वरकारणं कारणं कारणानां च कर्म तत्कर्म कारणं तपस्तत्फलदं सस्वत् तपस्वी सं च तापसं वन्दे नवघनश्यामं स्वात्मा रामं मनोहरं निष्कामं कामरूपं च कामघ्नं कामकारणं सर्वेश्वरं बीजरूपमनुत्तमं वेदरूपं वेदबीजं वेदोक्तफलदं फलं वेदज्ञं तत्विधानं च सर्ववेदविदां वरम् इत्युक्त्वा भक्तियुक्तश्च स उवास तदाज्ञया रत्नसिंहासने रम्ये पुरतः परमात्मनः। नारायणकृतं स्तोत्रं यः पठेत् सुसमाहितः त्रिसन्ध्यं यः पठे नित्यं पापं तस्य न विधते पुत्रार्थी लभते पुत्रं भार्यार्थी लभते प्रियां भ्रष्टराज्यो लभेद्राज्यं धनं भ्रष्टधनो लभेत् कारागारे विपद्ग्रस्तः स्तोत्रेणानेन मुच्यते रोगात् प्रमुच्यते रोगी वर्ष श्रुत्वा च संयतः। नारायण उवाच। वरं वरेण्यं वरदं वरार्हं वरकारणं कारणं कारणानां च कर्म तत्कर्म कारणं तपस्तत्फलदं सस्वत् तपस्वी सं च तापसं वन्दे नवघनश्यामं स्वात्मा रामं मनोहरं निष्कामं कामरूपं च कामघ्नं कामकारणं सर्वेश्वरं बीजरूपमनुत्तमं वेदरूपं वेदबीजं वेदोक्तफलदं फलं वेदज्ञं तत्विधानं च सर्ववेदविदां वरम् इत्युक्त्वा भक्तियुक्तश्च स उवास तदाज्ञया रत्नसिंहासने रम्ये पुरतः परमात्मनः। नारायणकृतं स्तोत्रं यः पठेत् सुसमाहितः त्रिसन्ध्यं यः पठे नित्यं पापं तस्य न विधते पुत्रार्थी लभते पुत्रं भार्यार्थी लभते प्रियां भ्रष्टराज्यो लभेद्राज्यं धनं भ्रष्टधनो लभेत् कारागारे विपद्ग्रस्तः स्तोत्रेणानेन मुच्यते रोगात् प्रमुच्यते रोगी वर्ष श्रुत्वा च संयतः। नारायण उवाच। वरं वरेण्यं वरदं वरार्हं वरकारणं कारणं कारणानां च कर्म तत्कर्म कारणं तपस्तत्फलदं सस्वत् तपस्वी सं च तापसं वन्दे नवघनश्यामं स्वात्मा रामं मनोहरं निष्कामं कामरूपं च कामघ्नं कामकारणं सर्वेश्वरं बीजरूपमनुत्तमं वेदरूपं वेदबीजं वेदोक्तफलदं फलं वेदज्ञं तत्विधानं च
सर्ववेदविदां वरम् इत्युक्त्वा भक्तियुक्तश्च स उवास तदाज्ञया रत्नसिंहासने रम्ये पुरतः परमात्मनः। नारायणकृतं स्तोत्रं यः पठेत् सुसमाहितः त्रिसन्ध्यं यः पठे नित्यं पापं तस्य न विधते। पुत्रार्थी लभते पुत्रं भार्यार्थी लभते प्रियां भ्रष्टराज्यो लभेद्राज्यं धनं भ्रष्टधनो लभेत्। कारागारे विपद्ग्रस्तः स्तोत्रेणानेन मुच्यते रोगात् प्रमुच्यते रोगी वर्ष श्रुत्वा च संयतः। नारायण उवाच वरं वरेण्यं वरदं वरार्हं वरकारणं कारणं कारणानां च कर्म तत्कर्म कारणं तपस्तत्फलदं सस्वत् तपस्वी सं च तापसं वन्दे नवघनश्यामं स्वात्मारामं मनोहरं निष्कामं कामरूपं च कामघ्नं कामकारणं सर्वेश्वरं सर्व बीजरूपमनुत्तमं वेदरूपं वेदबीजं वेदोक्तफलदं फलं वेदज्ञं तत्विधानं च सर्ववेदविदां वरम् इत्युक्त्वा भक्तियुक्तश्च स उवास तदाज्ञया रत्नसिंहासने रम्ये पुरतः परमात्मनः। नारायणकृतं स्तोत्रं यः पठेत् सुसमाहितः त्रिसन्ध्यं यः पठे नित्यं पापं तस्य न विधते। पुत्रार्थी लभते पुत्रं भार्यार्थी लभते प्रियां भ्रष्टराज्यो लभेद्राज्यं धनं भ्रष्टधनो लभेत्। कारागारे विपद्ग्रस्तः स्तोत्रेणानेन मुच्यते रोगात् प्रमुच्यते रोगी वर्ष श्रुत्वा च संयतः। नारायण उवाच वरं वरेण्यं वरदं वरार्हं वरकारणं कारणं कारणानां च कर्म तत्कर्म कारणं तपस्तत्फलदं सस्वत् तपस्वी सं च तापसं वन्दे नवघनश्यामं स्वात्मारामं मनोहरं निष्कामं कामरूपं च कामघ्नं कामकारणं सर्वेश्वरं सर्व बीजरूपमनुत्तमं वेदरूपं वेदबीजं वेदोक्तफलदं फलं वेदज्ञं तत्विधानं च सर्ववेदविदां वरम् इत्युक्त्वा भक्तियुक्तश्च स उवास तदाज्ञया रत्नसिंहासने रम्ये पुरतः परमात्मनः। नारायणकृतं स्तोत्रं यः पठेत् सुसमाहितः त्रिसन्ध्यं यः पठे नित्यं पापं तस्य न विधते। पुत्रार्थी लभते पुत्रं भार्यार्थी लभते प्रियां भ्रष्टराज्यो लभेद्राज्यं धनं भ्रष्टधनो लभेत्। कारागारे विपद्ग्रस्तः स्तोत्रेणानेन मुच्यते रोगात् प्रमुच्यते रोगी वर्ष श्रुत्वा च संयतः।
नारायण उवाच वरं वरेण्यं वरदं वरार्हं वरकारणं कारणं कारणानां च कर्म तत्कर्म कारणं तपस्तत्फलदं सस्वत् तपस्वी सं च तापसं वन्दे नवघनश्यामं स्वात्मारामं मनोहरं निष्कामं कामरूपं च कामघ्नं कामकारणं सर्वेश्वरं बीजरूपमनुत्तमं वेदरूपं वेदबीजं वेदोक्तफलदं फलं वेदज्ञं तद्विधानं च सर्ववेदविदां वरम् इत्युक्त्वा भक्तियुक्तश्च स उवास तदाज्ञया रत्नसिंहासने रम्ये पुरतः परमात्मनः नारायणकृतं स्तोत्रं यः पठेत् सुसमाहितः त्रिसन्ध्यं यः पठे नित्यं पापं तस्य न विधते पुत्रार्थी लभते पुत्रं भार्यार्थी लभते प्रियां भ्रष्टराज्यो लभेद्राज्यं धनं भ्रष्टधनो लभेत् कारागारे विपद्ग्रस्तः स्तोत्रेणानेन मुच्यते रोगात् प्रमुच्यते रोगी वर्ष श्रुत्वा च संयतः नारायण उवाच वरं वरेण्यं वरदं वरार्हं वरकारणं कारणं कारणानां च कर्म तत्कर्म कारणं तपस्तत्फलदं सस्वत् तपस्वी सं च तापसं वन्दे नवघनश्यामं स्वात्मारामं मनोहरं निष्कामं कामरूपं च कामघ्नं कामकारणं सर्वेश्वरं बीजरूपमनुत्तमं वेदरूपं वेदबीजं वेदोक्तफलदं फलं वेदज्ञं तद्विधानं च सर्ववेदविदां वरम् इत्युक्त्वा भक्तियुक्तश्च स उवास तदाज्ञया रत्नसिंहासने रम्ये पुरतः परमात्मनः नारायणकृतं स्तोत्रं यः पठेत् सुसमाहितः त्रिसन्ध्यं यः पठे नित्यं पापं तस्य न विधते पुत्रार्थी लभते पुत्रं भार्यार्थी लभते प्रियां भ्रष्टराज्यो लभेद्राज्यं धनं भ्रष्टधनो लभेत् कारागारे विपद्ग्रस्तः स्तोत्रेणानेन मुच्यते रोगात् प्रमुच्यते रोगी वर्ष श्रुत्वा च संयतः नारायण उवाच वरं वरेण्यं वरदं वरार्हं वरकारणं कारणं कारणानां च कर्म तत्कर्म कारणं तपस्तत्फलदं सस्वत् तपस्वी सं च तापसं वन्दे नवघनश्यामं स्वात्मारामं मनोहरं निष्कामं कामरूपं च कामघ्नं कामकारणं सर्वेश्वरं बीजरूपमनुत्तमं वेदरूपं वेदबीजं वेदोक्तफलदं फलं वेदज्ञं तद्विधानं च सर्ववेदविदां वरम् इत्युक्त्वा
इत्युक्त्वा भक्तियुक्तश्च स उवास तदाज्ञया रत्नसिंहासने रम्ये पुरतः परमात्मनः। नारायणकृतं स्तोत्रं यः पठेत् सुसमाहितः त्रिसन्ध्यं यः पठे नित्यं पापं तस्य न विधते। पुत्रार्थी लभते पुत्रं भार्यार्थी लभते प्रियां भ्रष्टराज्यो लभेद्राज्यं धनं भ्रष्टधनो लभेत्। कारागारे विपद्ग्रस्तः स्तोत्रेणानेन मुच्यते रोगात् प्रमुच्यते रोगी वर्षश्रुत्वा च संयतः। नारायण उवाच वरं वरेण्यं वरदं वरार्हं वरकारणं कारणं कारणानां च कर्म तत्कर्म कारणं तपस्तत्फलदं सस्वत् तपस्वी सं च तापसं वन्दे नवघनश्यामं स्वात्मारामं मनोहरं निष्कामं कामरूपं च कामघ्नं कामकारणं सर्वे सर्वेश्वरं सर्व बीजरूपमनुत्तमं वेदरूपं वेदबीजं वेदोक्तफलदं फलं वेदज्ञं तत्विधानं च सर्ववेदविदां वरम् इत्युक्त्वा भक्तियुक्तश्च स उवास तदाज्ञया रत्नसिंहासने रम्ये पुरतः परमात्मनः। नारायणकृतं स्तोत्रं यः पठेत् सुसमाहितः त्रिसन्ध्यं यः पठे नित्यं पापं तस्य न विधते। पुत्रार्थी लभते पुत्रं भार्यार्थी लभते प्रियां भ्रष्टराज्यो लभेद्राज्यं धनं भ्रष्टधनो लभेत्। कारागारे विपद्ग्रस्तः स्तोत्रेणानेन मुच्यते रोगात् प्रमुच्यते रोगी वर्षश्रुत्वा च संयतः। नारायण उवाच वरं वरेण्यं वरदं वरार्हं वरकारणं कारणं कारणानां च कर्म तत्कर्म कारणं तपस्तत्फलदं सस्वत् तपस्वी सं च तापसं वन्दे नवघनश्यामं स्वात्मारामं मनोहरं निष्कामं कामरूपं च कामघ्नं कामकारणं सर्वे सर्वेश्वरं सर्व बीजरूपमनुत्तमं वेदरूपं वेदबीजं वेदोक्तफलदं फलं वेदज्ञं तत्विधानं च सर्ववेदविदां वरम् इत्युक्त्वा भक्तियुक्तश्च स उवास तदाज्ञया रत्नसिंहासने रम्ये पुरतः परमात्मनः। नारायणकृतं स्तोत्रं यः पठेत् सुसमाहितः त्रिसन्ध्यं यः पठे नित्यं पापं तस्य न विधते। पुत्रार्थी लभते पुत्रं भार्यार्थी लभते प्रियां भ्रष्टराज्यो लभेद्राज्यं धनं भ्रष्टधनो लभेत्। कारागारे विपद्ग्रस्तः स्तोत्रेणानेन मुच्यते रोगात् प्रमुच्यते रोगी वर्षश्रुत्वा च संयतः। नारायण उवाच
वरं वरेण्यं वरदं वरार्हं वरकारणं कारणं कारणानां च कर्म तत्कर्म कारणं तपस्तत्फलदं सस्वत् तपस्वी सं च तापसं वन्दे नवघनश्यामं स्वात्मारामं मनोहरं निष्कामं कामरूपं च कामघ्नं कामकारणं सर्वे सर्वेश्वरं सर्व बीजरूपमनुत्तमं वेदरूपं वेदबीजं वेदोक्तफलदं फलं वेदज्ञं तत्विधानं च सर्ववेदविदां वरम् इत्युक्त्वा भक्तियुक्तश्च स उवास तदाज्ञया रत्नसिंहासने रम्ये पुरतः परमात्मनः नारायणकृतं स्तोत्रं यः पठेत् सुसमाहितः त्रिसन्ध्यं यः पठे नित्यं पापं तस्य न विधते पुत्रार्थी लभते पुत्रं भार्यार्थी लभते प्रियां भ्रष्टराज्यो लभेद्राज्यं धनं भ्रष्टधनो लभेत् कारागारे विपद्ग्रस्तः स्तोत्रेणानेन मुच्यते रोगात् प्रमुच्यते रोगी वर्ष श्रुत्वा च संयतः।